कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यैते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नन्दायै ते नमस्तेस्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यै ते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नम कमलहस्ताय वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलं गृहेषु सर्वदास्माकं देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यै ते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नमः नन्दायै ते नमस्ते स्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यैते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलम् गृहेषु सर्वदास्माकं देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुर्मदेवी वासव्यैते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नन्दायै ते नमस्तेस्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यै ते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु स्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलं गृहेषु सर्वदास्माकं देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यै ते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नमः नन्दायै ते नमस्ते स्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यैते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यैते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्ते स्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्पादपद्मविन्यासं चन्द्रमण्डलशीतलम् गृहेषु सर्वदास्माकं देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यैते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनु देवी वासव्यै ते नमो नन्दायै ते नमस्तेस्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यै ते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलं गृहेषु सर्वदास्माकं, देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यै ते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नमः नन्दायै ते नमस्ते स्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यैते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलम् गृहेषु सर्वदास्माकं देहि श्री परमेश्वरी नमो देव्यै सुभद्रायै कन्यकायै नमो नमः शुभं कुरु महादेवी वासव्यैते नमो नमः जयायै चन्द्ररूपायै चण्डिकायै नमो नमः शान्तिमावहनो देवी वासव्यै ते नमो नन्दायै ते नमस्तेस्तु गौर्यै देव्यै नमो नमः पाहिनपुत्रदारांश्च वासव्यै ते नमो नमः अपर्णायै नमस्तेस्तु गौर्यै देव्यै नमो नमः नमः कमलहस्तायै वासव्यै ते नमो नमः चतुर्भुजायै शर्वाण्यै शुकपाण्यै नमो नमः सुमुखायै नमस्तेस्तु वासव्यैते कुलालये कमलायै नमस्तेस्तु विष्णुनेत्रकुलालये मृडान्यैते नमस्तेस्तु वासव्यैते नमो नमः समशीतलपादायै नमस्ते परमेश्वरी श्रियं नो देहि मातस्त्वं वासव्यैते नमो नमः त्वत्पादपद्मविन्यासं चन्द्रमण्डलशीतलं गृहेषु सर्वदास्माकं, देहि श्री परमेश्वरी